श्री शिव सहस्रनाम स्तोत्रम्। वन्दे शम्भुं उमापतिं सुरगुरुं, वन्दे जगत्कारणं, वन्दे पन्नगभूषणं मृगधरं, वन्दे पशूनां पतिं, वन्दे शुद्धशशाङ्कवर्णिनयनं, वन्दे मुकुन्दप्रियं, वन्दे भक्तजनाश्रयं च वरदं, वन्दे शिवं शङ्करम्। ॐ स्थिरः स्थाणुः प्रभुर्भानुः, प्रवरो वरदो वरः, सर्वात्मा सर्वविख्यातः, सर्वः सर्वकरो भवः, जटी चर्मी शिखण्डी च, सर्वाङ्गः सर्वभावनः, हरश्च हरिणाक्षश्च, सर्वभूतहरः प्रभुः, प्रवृत्तिश्च निवृत्तिश्च, नियतः शाश्वतो ध्रुवः, श्मशानवासी भगवान्, खचरो गोचरोर्दनः, अविवाद्यो महाकर्मा, तपस्वी भूतभावनः, उन्मत्तवेषः प्रजच्छन्नः, सर्वलोके प्रजापतिः, महारूपो महाकायो, वृषरूपो महायशः, महात्मा सर्वभूतात्मा, विश्वरूपो महाहनुः, लोकपालो अन्तर्हितात्मा, प्रसादो हृदयार्दभिः, पवित्रं च महाश्चैव, नियमो नियमाश्रितः, सर्वकर्मा स्वयंभूतः, आदिरादिकरो निधिः, सहस्राक्षो विशालाक्षः, सोमो नक्षत्रसाधकः, चन्द्रसूर्यस्य निःकेतुर्ग्रहो ग्रहपतिर्वरः, अत्रिरत्रयान्नमस्कर्ता, मृगबाणार्पणो नघः, महातपा घोरतपा, आदिनो दीनसाधकः, संवत्सरकरो मन्त्रः, प्रमाणं परमं तपः, योगी योज्यो महाबीजो, महारेता महाबलः, सुवर्णरेताः सर्वज्ञः, सुबीजो बीजवाहनः, दशबाहुस्त्वनिमिषो, नीलकण्ठः उमापतिः, विश्वरूपः स्वयं श्रेष्ठो, बलवीरो बलोगणः, गणकर्ता गणपतिर्दिग्वासाः काम एव च, मन्त्रवित् परमो मन्त्रः, सर्वभावकरो हरः, कमण्डलुधरो धन्वी, वानहस्तः कपालवान्, अशनीशतघ्नी खड्गी, पट्टिसी चायुधी महान्, श्रुभहस्तः सुरूपश्च, तेजस्तेजस्करो निधिः, उष्णिसी च सुवक्त्रश्च, उदग्रो विनस्तस्तथा, दीर्घश्च हरिकेशश्च, सुतीर्थः कृष्ण एव च, शृगालरूपः सिद्धार्थो, मुण्डः सर्वशुभङ्करः, अजश्च बहुरूपश्च, गन्धधारी कपर्दपि, ऊर्ध्वरेता ऊर्ध्वलिङ्ग, ऊर्ध्वशायी नभस्थलः, त्रिजटी चिरवासाश्च, रुद्रः सेनापतिर्विभुः, अहश्चरो नक्तं चरस्तिं, ममन्युः सुवर्चसः, गजः कालो, लोकधाता गुणाकरः, सिंहशार्दूलरूपश्च, आर्धचर्माम्बरावृतः, कालयोगी महानादः, सर्वकामांश्चतुष्पथः, निशाचरः प्रेतचारी, भूतचारी महेश्वरः, बहुभूतो बहुधरः, स्वरभारनूर्मितो गतिः, नृत्यप्रियो नित्यनर्तो, नर्तकः सर्वलालसः, घोरो महातपः पाशो, नित्यो गिरिरुहो नभः, सहस्रहस्तो विजयो, व्यवसायो ह्रान्तन्द्रितः, अघर्षणो घर्षणात्मा, यज्ञः कामनाशकः, दक्षयागापहारी च, सुसहो मध्यमस्तथा, तेजोपहारी बलः, मुदितो अर्थोजितो वरः, गम्भीरघोषो गम्भीरो, गम्भीरबलवाहनः, न्यग्रोधरूपो न्यग्रोधो, वृक्षकर्णा स्थितिर्विभुः, सुतीक्ष्णदशञ्चैव, महाकायो महाननः, विश्वक्सेनो हरिर्यज्ञः, संयुगापीडवाहनः, तीक्ष्णतापश्च हर्यश्वः, सहायः कर्मकालवित्, विष्णुप्रसादितो यज्ञः, समुद्रो वड्वामुखः, हुताशनसहायश्च, प्रशान्तात्मा हुताशनः, उग्रतेजा महातेजा, जन्यो विजयकालवित्, ज्योतिषामयनं सिद्ध
सिद्धे सर्वविग्रह एव च शिखी मंडी जटी ज्वाली मूर्तिजो मूर्धगो बली वेनवी पनवी ताली खली काले कंटक कटि नक्षत्र विग्रह मति गुण बुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुः विभागः सर्वगोमुखः विमोचनः सुशर्णो हिरण्यकवचोद्भवः मेघ्रजो बलचारी च महीचारी श्रुतस्तथा सर्वतुर्यनिनादी च सर्वतोद्य परिग्रह व्यालरूपो गुहावशी गुहोमाली तरंगवित् त्रिदशस्त्रीकालधृत् कर्म सर्वबन्ध विमोचनः बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः सांख्य प्रसादो दुर्वासा सर्वसाधु निषेवितः प्रस्कन्दनो विभागज्ञो तुल्यो यज्ञ विभागवित् सर्ववासः सर्वचारी दुर्वासा वासवो मरः हेमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रहः कर्ता सर्पचिरे निवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च शुभलो बलरूपधृक् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति ह्यवशः खगः रौद्ररूपो सुरादित्यो बहुरश्मिः सुवर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशे करो करः मुनिरात्मे निरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पति उन्मादो मदनः कामो ह्यश्वत्थोरकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपनो मृदुर्व्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भि चमुस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुरमधुरकलोचनः वाचस्पत्यो वाजसेनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तं च नन्दिर्नन्दकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहंता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः दम्भो ह्यदम्भो वयदम्भो वश्यो वश्करः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवच्छक्र एव च नीतिहर्ता नीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणोत्थ त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तितः स्वस्ति भावश्च भागी भागे करो लघु उत्संगश्च महांगश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो
महागोष्ठश्च महाहनो महानाशो महाकम्बुर्महाग्रीवः श्मशानभाक् महावक्षा महोरस्यो ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोऽठश्च महामायः पयोनिधिः महादन्तो महाद्रष्टो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुर्नलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः सामास्य ऋक्सहस्रमितेक्षणः यजुःपादे भुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनश्छविः नाभिर्नदीकरो भावः पुष्करस्थपतिस्थिरः द्वादशस्त्रासनचाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगनो गणकारश्च भूतवाहनसारथिः भस्माशयो भस्मगोप्ता भस्मभूतस्तरुघ्नः लोकपालस्तथा लोको महात्मा सर्वे पूजितः शुक्लस्त्रस्त्रीशुक्लः सम्पन्नः शुचिर्भूते निषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्मा मतिर्वरः विशालशाखस्तारमोष्ठो ह्यम्बुजालः सुनिश्चलः कपिलः कपिशः शुक्लः आयुश्चैव परोपरः गन्धर्वो ह्यादितिस्तार्क्षर्वः सुविज्ञेयः सुशारदः परश्वधायुधो देवः अनुकारी सुबान्धवः तुम्बवीनो महाक्रोधः ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यानिलो नलः बन्धनो बन्धकर्ता च सुबन्धना विमोचनः सुयज्ञारी सकामारी महाद्रष्टो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करोधनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुद्धन्यो नीलाभश्च चेकितानो हरिस्तथा अजयकपाश्च कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्तष्ट्वा ध्रुवोधरः प्रभावः सर्वगो वायुर्रव्या सविता रविः उसङ्गुश्च विधाता च मान्धाता भूतभावना विभुर्वर्णा विभावी च सर्वकामे गुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो विलोनलः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयोदर्वचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत् सर्वरत्नवित् कैलासगिरिवासी च हिमवदग्निर्संश्रयः कुलहारी कुलकर्ता बहुविद्यो बहुप्रदः वनिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजत्रुर्लोलश्च महोषधः सिद्धार्थकारी सिद्धार्थः छन्दो व्याकरणोत्तरः सिंहनादः सिंहद्रष्टा सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरो शारङ्गो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपतिः अहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो हाश्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृश्च युगाधिपः गोपालिर्गोपपतिर्ग्रामो गोचर्मे वष्णो हरिः हिरण्यबाहो
गुहापालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासनश्च तपःशक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकेशानुश्चरश्चलः आवेदनीयः आदेशः सर्वगन्धे सुखावहः तोरणस्तारणो वातः परिधिपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्यात्मा सहायश्च देवासुरपतिपतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्णवन् आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः शमामनायो शमामनायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नाङ्गो महावर्णनिपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोऽधिरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो योगकरो हरिः युगरूपो महारूपो महानागहनो वधः न्यायविवर्पणः पादः पण्डितो ह्याचलोपमः बहुमालो महामालः शशिहरसुलोचनः विस्तारो लवणः कूपः स्त्रीयुगः सफलोदयः त्रिलोचनो विष्णन्नाङ्गो मणिविद्धो जटाधरः बिन्दुविसर्गः सुमुखः शरः सर्वायुधः सः निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवानुत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्थालः करस्थाली ऊर्ध्वसंहननो महान् छत्रं सुछत्रा विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वनः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोकमृत् पवित्रं त्रिककुणमन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मादण्डविनिर्माता शतघ्निपाशे शक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्थिर्ब्रह्मकृद्ब्राह्मी ब्रह्माविद् ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजः स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातिरंहा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तर्णो नरः कर्णिकारः महाश्रग्वी नीलमौलिः पिनाकधृत् उमापतिरुमाकान्तो जाह्नवी धृतुमाधवः वरो वराहो वरदो वरेण्यः सोमहास्वनः महाप्रसादादोदमनः शत्रुः श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्त्रक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्य ऋषिवंशुरादित्यो विवस्वानेशवितामृतः व्यासः सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कलाकाष्ठालवा मात्रा मुहूर्ता छपाक्षणा विश्वक्षेत्रं प्रजाबीजं लिङ्गं माध्यस्तु निर्गमः सदसद्व्यक्तं व्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं विर्वाणम् आहलदानश्चैव
ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरमनस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणी देवादिदेवो देवर्षि देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवात्मा आत्मसम्भवः उद्भिदत्रिविक्रमो वैद्यो वीरजो नीरजो मरः ईडयो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो अग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रशानां प्रभवो व्ययः गृहकान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रो राजराजो निरामयः अभिरामः शूरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो चित्यं सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमानः श्रीवर्धनो जगते श्रीमानः श्रीवर्धनो जगतः ॐ नमः इति।